शिवसहस्रनामस्तोत्रम्। वासुदेव उवाच ततः सप्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षिर्नाम संग्रहमादितः। उपमन्युरुवाच ब्रह्म प्रोक्तैर्ऋषि प्रोक्तैर्वेद वेदांगसंभवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम्। श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म ब्रह्म प्रोक्तं सनातनम्। वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयैनं भवं देवं भक्तस्त्वं परमेश्वरम्। तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनम्। न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतीनाम् अपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते। कस्तस्य शक्नुयाद् वक्तुं गुणान् कार्श्चेन माधव। किं तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्ष्ये प्रसादात् तस्य धीमतः। अप्राप्य तु ततोऽनुज्ञां न शक्यः स्तोतुमीश्वरः। यदा तेनाभ्यनुज्ञातः स्तुतो वै स तदा मया अनादिनिधनस्याहं जगद्योनिर्महात्मनः। नाम्नां कञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः। वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः। शृणु नाम्नां चयं कृष्ण यदुक्तं पद्मयोनिना। दशनामसहस्राणि यान्याः प्रपितामहः तानि निर्मथ्य मनसा दध्नो घृतमिवोद्धृतं। गिरेः सारं यथा हेम पुष्पसारं यथा मधु घृतात् सारं यथा मण्डस्तथैतत्सारमुद्धृतं। सर्वपापापहमिदं चतुर्वेदसमन्वितं। प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना। माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत्। इदं भक्ताय दातव्यं श्रद्दधानास्तिकाय च नाश्रद्दधानरूपाय नास्तिकायाजितात्मने। यश्चाभ्यसूयते देवं कारणात्मानमीश्वरं स कृष्णनरकं याति सह पूर्वैः सहात्मजैः। इदं ध्यानम् इदं योगम् इदं ध्येयम् अनुत्तमम्। इदं जप्यम् इदं ज्ञानम् रहस्यमिदमुत्तमम्। यञ्जात्वा अन्तकालेऽपि गच्छेत् परमां गतिम्। पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम्। इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः
सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायम् ईश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्रापो तेन तण्डिकृतोऽभवत् स्वर्गाच्चैवात्र भूर्लोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् निगदिष्ये महाबाहो स्तवानाम् उत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम् तेजसामपि यत्तेजस्तपसामपि यत्तपः शान्तानामपि यः शान्तो द्वितीनामपि या द्वितिः दान्तानामपि यो दान्तो धीमतामपि या च्वधीः देवानामपि यो देव ऋषीणाम् अपि यस्पृशिः यज्ञानामपि यो यज्ञः शिवानाम् अपि यः शिवः रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि स्थिरः स्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खचरो गोचरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः पवित्रञ्च महाश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नघः महातपा घोरतपा अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासाः काम एव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धन्वी बाणहस्तः कपालवान् अशनी शतघ्नी खड्गी पट्टिशी चायुधी महान् स्रुवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च श्रीगालरूपः सिद्धार्थो
मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्द्यपिः ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजटी चीरवासाश्च रुद्रः सेनापतिर्विभुः अहश्यरो नक्तञ्चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः कालयोगी महानादः सर्वकामश्चतुष्पथः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपाः पाशो नित्यो गिरिर्हो नभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽर्थोजितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली वेणवी पणवी ताली खली कालकटङ्कटः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी श्रुतस्तथा सर्वतोर्यनिनादी च सर्वातोद्यपरिग्रहः व्यालरूपो गुहावासी गुहो माली तरङ्गवित् त्रिदशस्त्रिकालधृक्कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो तुल्यो यज्ञविभागवित् सर्ववासः सर्वचारी दुर्वासा वासवो मरः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रह कर्ता सर्पचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृक् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाति ह्यवशः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरो करः मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो ह्यश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः
भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च शश्रिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तावृत्तकस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशानः ईश्वरः कालो निशाचारी पिनाकवान् निमित्तस्थो निमित्तञ्च नन्दिर्नन्दिकरो हरिः नन्देश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवच्छक्र एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथत्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रोहुतो हविः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तथाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठश्च महाहनुः महानासो महाकम्बुर्महाग्रीवः श्मशानभात् महावक्षा महोरस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकोशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य ऋक्सहस्रामिते क्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्यकालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिष्कलः
कपिलः कपिशः शुक्ल आयुष्यैव परोपरः गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविज्ञेयः सुशारदः परश्वधायुधो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञारिः स कामारिर्महादष्ट्रो महायुधः बहुधा निन्दितः शर्वः शङ्करः शङ्करो धनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुद्न्यो नीलाभश्च चेकितानो हविस्तथा अजैकपाच कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुर्अर्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत् सर्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुः अलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिंहनादः सिंहदष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिः अहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनाम् प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः कान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुश्चरश्चलः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परिधिपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुसाढश्च ध्रुवोऽथ हरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः
रत्नप्रभूतो रत्नांगो महार्णवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो वधः न्यायनिर्वपणः पादः पंडितो ह्यचलोपमः बहुमालो महामालः शशीहरसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः विन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणाम् मन्थानो बहुलो वायुः सकलः सर्वलोचनः ततस्तालः करस्थाली ऊर्ध्वसंहननो महान् छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विलोपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गलः ब्रह्मदण्डविनिर्माता शतघ्नीपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्य ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजाः स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वातरम्भा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहास्रग्वी नीलमौलिः पिनाकधृत् उमापतिरुमाकान्तो जाह्नवी धृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुभा श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिः वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कलाः काष्ठा लवा मात्रा मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः सदसत् व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवातिदेवो देवर्षिर्देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजो मरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री
प्रासानां प्रभवोऽव्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रू राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमा गतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् यथा प्रधानं भगवान् इति भक्त्या स्तुतो मया यन्न ब्रह्मादयो देवा विदुस्तत्तेन नर्षयः स्तोतव्यमर्च्यं वन्द्यं च कः स्तोष्यति जगत्पतिम् भक्त्या त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमतां वरः शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भक्तः प्राप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्परम् स्तूयमानो महादेवस्तुष्यते नियतात्मभिः भक्तानुकम्पी भगवान् आत्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिकाः श्रद्दधानाश्च बहुभिर्जन्मभिः स्तवैः भक्त्या ह्यनन्यमीशानं परं देवं सनातनं कर्मणा मनसा वाचा भावेनामिततेजसः शयाना जाग्रमाणाश्च व्रजन्नुपविशंस्तथा उन्मिषन् निमिषश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तः स्तूयमानाश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिः अनन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा एतद् देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्ना निश्चला रुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणां येन यान्ति परां सिद्धिं तद्भावगतचेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरं प्रपन्नवत्सलो देवः संसारात् तान् समुद्धरेत् एवमन्ये विकुर्वन्ति देवाः संसारमोचनम् मनुष्याणामृते देवं नान्या शक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासाः स्तुतः कृष्ण तण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत् गीयते च स बुध्येत ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनं योगदं मोक्षदं चैव स्वर्गदं तौषधं तथा एवमेतत् पठन्ते च एकभक्त्या तु शङ्करं या गतिः साङ्ख्ययोगानां व्रजन्त्येतां गतिं तदा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकं चरेद् भक्तः प्राप्नुयादीप्सितं फलम् एतत् रहस्यं परमं ब्रह्मणो हृदि संस्थितं
ब्रह्मा प्रोवाच शक्राय, शक्रः प्रोवाच मृत्यवे, मृत्युः प्रोवाच रुद्रेभ्यो, रुद्रेभ्यस्तण्डिमागमत्। महता तपसा प्राप्तस्तण्डिना ब्रह्मसद्मनि, तण्डिः प्रोवाच शुक्राय, गौतमाय च भार्गवः। वैवस्वताय मनवे, गौतमः प्राह माधव, नारायणाय साध्याय, समाधिष्ठाय धीमते। यमाय प्राह भगवान्, साध्यो नारायणोच्युतः। नचिकेताय भगवान्, आह वैवस्वतो यमः। मार्कण्डेयाय वार्ष्णेय, नाचिकेतोऽभ्यभाषत। मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन, तवाप्यहममित्रघ्न स्तवं दद्यां ह्यविश्रुतम्। स्वर्गमारोग्यमायुष्यं धन्यं वेदेन संमितम्, नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसाः। पिशाचा यातु धाना वा, गुह्यका भुजगा अपि। यः पठेत् शुचिः पार्थ, ब्रह्मचारी जितेन्द्रियः। अभग्नयोगो वर्षं तु, सोऽश्वमेधफलं लभेत्। श्रीमहाभारते अनुशासनपर्वणि शिवसहस्रनामस्तोत्रम् सम्पूर्णम्। शिवाष्टोत्तरशतनामस्तोत्रम्। देवा ऊचुः जय शम्भो विभो रुद्र, स्वयंभो जय शङ्कर। जयेश्वर जयेशान, जय सर्वज्ञ कामद। नीलकण्ठ जय श्रीद, श्रीकण्ठ जय धूर्जटे। अष्टमूर्ते नन्तमूर्ते, महामूर्ते जयानघ। जय पापहरा नंग निःसंगा भंगनाशन। जय त्वं त्रिदशाधार, त्रिलोकेश त्रिलोचन। जय त्वं त्रिपथाधार, त्रिमार्ग त्रिभिरूर्जित। त्रिपुरारे त्रिधामूर्ते, जयैकत्रिजटात्मक। शशिशेखर शूलेश, पशुपाल शिवाप्रिय। शिवात्मक शिवश्रीद, सुहृच्छ्रीशतनोजय। जय सर्वेश भूतेश, गिरिश त्वं गिरीश्वर। जयोग्ररूप भीमेश, भवभर्ग जय प्रभो। जय दक्षाध्वरध्वंसिन्, अन्धकध्वंसकारक। रुण्डमालिन् कपालिंस्त्वं, भुजङ्गाजिनभूषण। दिगम्बर दिशां नाथ, व्योमकेश चितांपते। जयाधार निराधार, भस्माधार धराधर। देवदेव महादेव, देवतेशादिदैवत। वह्निवीर्य जयस्थानो, जयायो निज संभव। भव शर्व महाकाल, भस्मांग सर्पभूषण। त्र्यंबकस्थपते वाचां पते, भो जगतां पते। शिपिविष्टविरूपाक्ष, जयलिंग वृषध्वज। नीललोहित पिंगाक्ष,
जय खट्वाङ्गमण्डन कृत्तिवास अहिर्बुध्न्यमृडानीशजटाम्बुभृत् जगद्भ्रातर्जगन्मातर्जगत्तात जगद्गुरो पञ्चवक्त्र महावक्त्र कालवक्त्र गजास्य भृत् दशबाहो महाबाहो महावीर्य महाबल अघोर घोर वक्त्रत्वं सद्यो जात उमापते सदानंद महानंद नंदमूर्ते जयेश्वर एवमष्टोत्तरशतं नाम्नां देवकृतं तु ये शम्भोर्भक्त्या स्मरन्ति शृण्वन्ति च पठन्ति च न तापास्त्रिविधास्तेषां न शोको न रुजादयः ग्रहगोचरपीडा च तेषां क्वापि न विद्यते श्रीः प्रज्ञारोग्यमायुष्यं सौभाग्यं भाग्यमुन्नतिं विद्या धर्मे मतिः शम्भोर्भक्तिस्तेषां न संशयः। श्रीस्कन्दमहापुराणे सह्याद्रिखण्डे शिवाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। शिवनामावल्यष्टकम्। हे चन्द्रचूडमदनान्तकशूलपाणे स्थाणो गिरीश गिरिजेश महेश शम्भो भूतेश भीतभयसूदनमामनाथं संसार दुःख गहना जगदीश रक्ष। हे पार्वती हृदय वल्लभ चन्द्रमौले भूताधिप प्रमथनाथ गिरीश जाप। हे वामदेव भवरुद्र पिनाक पाणे संसार दुःख गहना जगदीश रक्ष। हे नीलकंठ वृषभध्वज पंचवक्त्र लोकेश शेषवलयं प्रमथेश शर्व। हे धूर्जटे पशुपते गिरिजापते मां संसार दुःख गहना जगदीश रक्ष। हे विश्वनाथ शिव शंकर देव देव गंगाधर प्रमथनायक नंदिकेश विश्वेश्वरांधकरिपो हर लोकनाथ संसार दुःख गहना जगदीश रक्ष। वाराणसीपुरपते मणिकर्णिकेश वीरेश दक्षमखकाल विभो गणेश सर्वज्ञ सर्वहृदयैकनिवासनाथ संसार दुःख गहना जगदीश रक्ष। श्रीमन्महेश्वर कृपामय हे दयालो हे व्योमकेश शितिकंठ गणाधिनाथ भस्मांगराग द्रकपाल कलापमाल संसार दुःख गहना जगदीश रक्ष।
कैलासशैलविनिवास वृषाकपेः मृत्युञ्जय त्रिनयन त्रिजगन्निवास नारायण प्रियमदापह शक्तिनाथ संसार दुःख गहना जगदीश रक्ष विश्वेश विश्वभवनाशक विश्वरूप विश्वात्मक त्रिभुवनैक गुणाभिवेश हे विश्वबंधु करुणामय दीनबंधो संसार दुःख गहना जगदीश रक्ष गौरी विलास भवनाय महेश्वराय पैशाननाय शरणागत रक्षकाय शर्वाय सर्वजगतामधिपाय तस्मै दारिद्र्य दुःख दहनाय नमः शिवाय श्रीमत् शंकराचार्य विरचितं शिवनामावल्यष्टकम् सम्पूर्णम्।